श्रीलक्ष्मीनारायण हृदयस्तोत्रम्। श्रीगणेशाय नमः। अथ ध्यानम्। उद्यादादित्यसङ्काशं पीतवासं चतुर्भुजं शङ्खचक्रगदापाणिं ध्याये लक्ष्मीपतिं हरिं। त्रैलोक्याधारचक्रं तदुपरि कमठं तत्र चानन्तभोगी। तन्मध्ये भूमिपद्माङ्कुश शिखरदलं कर्णिकाभूतमेरुं। तत्रस्थं शान्तमूर्तिं मणिमयमुकुटं कुण्डलोद्भासिताङ्गं लक्ष्मीनारायणाख्यं सरसिजनयनं सन्ततं चिन्तयामि। नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तुते। नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायण नमोऽस्तुते। नारायणः परं धाम ध्यानं नारायणः परः नारायण परो धर्मो नारायण नमोऽस्तुते। नारायणः परो वेद्यः विद्या नारायणः परः विश्वं नारायणः साक्षात् नारायण नमोऽस्तुते। नारायणाद्विधिर्जातो जातो नारायणाद्भवः जातो नारायणादिन्द्रो नारायण नमोऽस्तुते। रविर्नारायणस्तेजः चन्द्रो नारायणो महः वह्निर्नारायणः साक्षात् नारायण नमोऽस्तुते। नारायण उपास्यः स्याद्गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तुते। नारायणः फलं मोक्षं सिद्धिर्नारायणः सुखं सेव्यो नारायणः शुद्धो नारायण नमोऽस्तुते। नारायण त्वमेवासि दहराख्ये हृदि स्थितः प्रेरकः प्रेर्यमाणानां त्वया प्रेरित मानसः। त्वद्याज्ञां शिरसा धृत्वा जपामि जन्पावनं नानोपासनमार्गाणां भवत्कृद्भावबोधकः नानोपासनमार्गाणां भवत्कृद्भावबोधकः। भावार्थकृद्भवातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं। त्वधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेतां च पुरस्कृत्य सर्वकामान् प्रदर्शय। न मे त्वदन्यस्तत्रास्ति त्वदन्यन्न हि दैवतं न मे त्वदन्यस्तत्रास्ति त्वदन्यन्न हि दैवतं। त्वदन्यं न हि जानामि पालकं पुण्यवर्धनं। यावत् सांसारिको भावो मनसस्थो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वथा सर्वदा विभो। पापिनामहमेवाग्र्यो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तौ कोत्र दयनीयो मदन्योऽस्ति तौ कोत्र जगत्त्रये। त्वयाहं नैव सृष्टश्चैन्न स्यात् तौ दयालुता आमयो वा न सृष्टश्चेदौषधस्य वृथोदयः। पापसङ्घपरिश्रान्तं पापात्मा पापरुद्धृत त्वदन्यः कोत्र पापेभ्यस्त्रातास्ति जगति तले। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव सेव्यश्च गुरुस्त्वमेव त्वमेव सर्वं मम देवदेव। प्रार्थनादशकं चैव मूलाष्टकमतः परं यः पठेत् शृणुयान्नित्यं तस्य लक्ष्मी स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चेत्तद्विना कृतं
तत्सर्वं निष्फलं प्रोक्तं लक्ष्मी क्रुध्यति सर्वदा। एतत् संकलितं स्तोत्रं सर्वकामफलप्रदं। लक्ष्मीहृदयकं चैव तथा नारायणात्मकं जपेद्यः संकलीकृत्य सर्वाभीष्टं वाप्नुयात्। नारायणहृदयमादौ जपत्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः। पुनर्नारायणं जपत्वा पुनर्लक्ष्मीनुतिं जपेत्। पुनर्नारायणं जाप्यं संकलीकरणं भवेत्। एवं मध्ये द्विवारेण जपेत् संकलितं तु तत् लक्ष्मीहृदयकं स्तोत्रं सर्वकामप्रकाशितं। तद्वज्जपादिकं कुर्याद् तत्संकलितं शुभं। सर्वकामान् वाप्नोति आधिव्याधिभयं तदा। सर्वकामान् वाप्नोति आधिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यान् सर्वत्र प्रकाशयेत्। इति गुह्यतं शास्त्रं प्राप्तं ब्रह्मादिकैः पुरा। तस्मात् सर्वप्रयत्नेन गोपयेत् साधयेत् सुधीः। यत्र पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं। यत्रे तत्पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं। भूतपैशाचवेताल भयं नैव तु सर्वदा। लक्ष्मीहृदयकं प्रोक्तं विधिना साधयेत् सुधीः। भृगुवारे च रात्रौ च पूजयेत् पुस्तकद्वयं। सर्वथा सर्वदा सत्यं गोपयेत् साधयेत् सुधीः। गोपनात् साधनाल्लोके धन्यो भवति तत्त्वतः। उद्यादादित्यसङ्काशं पीतवासं चतुर्भुजं शङ्खचक्रगदापाणिं ध्याये लक्ष्मीपतिं हरिं। त्रैलोक्याधारचक्रं तदुपरि कमठं तत्र चानन्तभोगी। तन्मध्ये भूमिपद्माङ्कुश शिखरदलं कर्णिकाभूतमेरुं। तत्रस्थं शान्तमूर्तिं मणिमयमुकुटं कुण्डलोद्भासिताङ्गं। लक्ष्मीनारायणाख्यं सरसिजनयनं सन्ततं चिन्तयामि। नारायणः परं ज्योतिरात्मा नारायणः परः। नारायणः परं ब्रह्म नारायण नमोऽस्तु ते। नारायणः परो देवो धाता नारायणः परः। नारायणः परो धाता नारायण नमोऽस्तु ते। नारायणः परं धाम ध्यानं नारायणः परः। नारायण परो धर्मो नारायण नमोऽस्तु ते। नारायणः परो वेद्यः विद्या नारायणः परः। विश्वं नारायणः साक्षात् नारायण नमोऽस्तु ते। नारायणाद्विधिर्जातो जातो नारायणाद्भवः। जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते। रविर्नारायणस्तेजः चन्द्रो नारायणो महः। वह्निर्नारायणः साक्षात् नारायण नमोऽस्तु ते। नारायण उपास्यः स्याद्गुरुनारायणः परः। नारायणः परो बोधो नारायण नमोऽस्तु ते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं। सेव्यो नारायणः शुद्धो नारायण नमोऽस्तु ते। नारायण त्वमेवासि दहराख्ये हृदि स्थितः। प्रेरकः प्रेर्यमाणानां त्वया प्रेरित मानसः। त्वद्याज्ञां शिरसा धृत्वा जपामि जन्पावनं। नानोपासनमार्गाणां भवत्कृद्भावबोधकः। नानोपासनमार्गाणां भवत्कृद्भावबोधकः। भावार्थकृद्भवातीतो भवसौख्यप्रदो मम।
त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेतां च पुरस्कृत्य सर्वकामान् प्रदर्शय न मे त्वदन्यस्तत्रास्ति त्वदन्यन्न हि दैवतं न मे त्वदन्यस्तत्रास्ति त्वदन्यन्न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यवर्धनं यावत् सांसारिको भावो मनसस्थो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वथा सर्वदा विभो पापिनामहमेवाग्र्यो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तव कोत्र दयनीयो मदन्योऽस्ति तव कोत्र जगत्त्रये त्वयाहं नैव सृष्टश्चैन्न स्यात् तव दयालुता आमयो वा न सृष्टश्चेदौषधस्य वृथोदयः पापसङ्घपरिश्रान्तं पापात्मा पापरुद्धृत त्वदन्यः कोत्र पापेभ्यस्त्रातास्ति जगति तले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव सेव्यश्च गुरुस्त्वमेव सर्वं मम देवदेव प्रार्थनादशकं चैव मूलाष्टकमतः परं यः पठेत् शृणुयान्नित्यं तस्य लक्ष्मी स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चेत्तद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मी क्रुध्यति सर्वदा एतत् संकलितं स्तोत्रं सर्वकामफलप्रदं लक्ष्मीहृदयकं चैव तथा नारायणात्मकं जपेद्यः संकलीकृत्य सर्वाभीष्टं वाप्नुयात् नारायणहृदयमादौ जपत्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जपत्वा पुनर्लक्ष्मीनुतिं जपेत् पुनर्नारायणं जाप्यं संकलीकरणं भवेत् एवं मध्ये द्विवारेण जपेत् संकलितं तु तत् लक्ष्मीहृदयकं स्तोत्रं सर्वकामप्रकाशितं तद्वज्जपादिकं कुर्याद् तत्संकलितं शुभं सर्वकामान् वाप्नोति आधिव्याधिभयं तदा सर्वकामान् वाप्नोति आधिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यान् सर्वत्र प्रकाशयेत् इति गुह्यतं शास्त्रं प्राप्तं ब्रह्मादिकैः पुरा तस्मात् सर्वप्रयत्नेन गोपयेत् साधयेत् सुधीः यत्र पुस्तकं तिष्ठेल्लक्ष्मीनारायणात्मकं यत्र तत्पुस्तकं तिष्ठेल्लक्ष्मीनारायणात्मकं भूतपैशाचवेतालभयं नैव तु सर्वदा लक्ष्मीहृदयकं प्रोक्तं विधिना साधयेत् सुधीः भृगुवारे च रात्रौ च पूजयेत् पुस्तकद्वयं सर्वथा सर्वदा सत्यं गोपयेत् साधयेत् सुधीः गोपनात् साधनाल्लोके धन्यो भवति तत्त्वतः उद्यादादित्यसङ्काशं पीतवासं चतुर्भुजं शङ्खचक्रगदापाणिं ध्याये लक्ष्मीपतिं हरिं त्रैलोक्याधारचक्रं तदुपरि कमठं तत्र चानन्तभोगी तन्मध्ये भूमिपद्माङ्कुश शिखरदलं कर्णिकाभूतमेरुं तत्रस्थं शान्तमूर्तिं मणिमयमुकुटं कुण्डलोद्भासिताङ्गं लक्ष्मीनारायणाख्यं सरसिजनयनं सन्ततं चिन्तयामि नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तु ते नारायणः परो देवो धाता नारायणः परः
नारायणः परो धाता नारायण नमोऽस्तुते। नारायणः परं धाम ध्यानं नारायणः परः नारायण परो धर्मो नारायण नमोऽस्तुते। नारायणः परो वेद्यः विद्या नारायणः परः विश्वं नारायणः साक्षान् नारायण नमोऽस्तुते। नारायणाद्विधिर्जातो जातो नारायणाद्भवः जातो नारायणादिन्द्रो नारायण नमोऽस्तुते। रविर्नारायणस्तेजः चन्द्रो नारायणो महः वह्निर्नारायणः साक्षान्नारायण नमोऽस्तुते। नारायण उपास्यः स्याद्गुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तुते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सेव्यो नारायणः शुद्धो नारायण नमोऽस्तुते। नारायण त्वमेवासि दहराख्ये हृदि स्थितः प्रेरकः प्रेर्यमाणानां त्वया प्रेरित मानसः। त्वद्याज्ञां शिरसा धृत्वा जपामि जन्पावनं नानोपासन्मार्गाणां भवत्कृद्भावबोधकः। नानोपासन्मार्गाणां भवत्कृद्भावबोधकः। भावार्थकृद्भवातीतो भवसौख्यप्रदो मम त्वन्माया मोहितं विश्वं त्वयैव परिकल्पितं। त्वधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेतां च पुरस्कृत्य सर्वकामान् प्रदर्शयः। न मे त्वदन्यस्तत्रास्ति त्वदन्यन्न हि दैवतं न मे त्वदन्यस्तत्रास्ति त्वदन्यन्न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यवर्धनं। यावत् सांसारिको भावो मनसस्थो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वथा सर्वदा विभो। पापिनामहमेवाग्र्यो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तौ कोत्र दयनीयो मदन्योऽस्ति तौ कोत्र जगत्त्रये। त्वयाहं नैव सृष्टश्चैन्न स्यात् तौ दयालुता आमयो वा न सृष्टश्चेदौषधस्य वृथोदयः। पापसङ्घपरिश्रान्तं पापात्मा पापरुद्धृत त्वदन्यः कोत्र पापेभ्यस्त्रातास्ति जगति तले। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव सेव्यश्च गुरुस्त्वमेव सर्वं मम देवदेव। प्रार्थनादशकं चैव मूलाष्टकमतः परं यः पठेत् शृणुयान्नित्यं तस्य लक्ष्मी स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चेत्तद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मी क्रुध्यति सर्वदा। एतत् संकलितं स्तोत्रं सर्वकामफलप्रदं लक्ष्मीहृदयकं चैव तथा नारायणात्मकं जपेद्यः संकलीकृत्य सर्वाभीष्टं वाप्नुयात्। नारायणहृदयमादौ जपत्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जपत्वा पुनर्लक्ष्मीनुतिं जपेत्। पुनर्नारायणं जाप्यं संकलीकरणं भवेत्। एवं मध्ये द्विवारेण जपेत् संकलितं तु तत् लक्ष्मीहृदयकं स्तोत्रं सर्वकामप्रकाशितं। तद्वज्जपादिकं कुर्याद् तत्संकलितं शुभं सर्वकामान् वाप्नोति आधिव्याधिभयं तदा। सर्वकामान् वाप्नोति आधिव्याधिभयं हरेत्।
गोप्यमेतत् सदा कुर्यान् सर्वत्र प्रकाशयेत् इति गुह्यतं शास्त्रं प्राप्तं ब्रह्मादिकैः पुरा। तस्मात् सर्वप्रयत्नेन गोपयेत् साधयेत् सुधीः। यत्र पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं यत्रे तत्पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं भूतपैशाचवेताल भयं नैव तु सर्वदा। लक्ष्मीहृदयकं प्रोक्तं विधिना साधयेत् सुधीः। भृगुवारे च रात्रौ च पूजयेत् पुस्तकद्वयं सर्वथा सर्वदा सत्यं गोपयेत् साधयेत् सुधीः। गोपनात् साधनाल्लोके धन्यो भवति तत्त्वतः। उद्यादादित्यसङ्काशं पीतवासं चतुर्भुजं शङ्खचक्रगदापाणिं ध्याये लक्ष्मीपतिं हरिं। त्रैलोक्याधारचक्रं तदुपरि कमठं तत्र चानन्तभोगी तन्मध्ये भूमिपद्माङ्कुशशिखरदलं कर्णिकाभूतमेरुं तत्रस्थं शान्तमूर्तिं मणिमयमुकुटं कुण्डलोद्भासिताङ्गं लक्ष्मीनारायणाख्यं सरसिजनयनं सन्ततं चिन्तयामि। नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तुते। नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायण नमोऽस्तुते। नारायणः परं धाम ध्यानं नारायणः परः नारायण परो धर्मो नारायण नमोऽस्तुते। नारायणः परो वेद्यः विद्या नारायणः परः विश्वं नारायणः साक्षात् नारायण नमोऽस्तुते। नारायणाद्विधिर्जातो जातो नारायणाद्भवः जातो नारायणादिन्द्रो नारायण नमोऽस्तुते। रविर्नारायणस्तेजः चन्द्रो नारायणो महः वह्निर्नारायणः साक्षात् नारायण नमोऽस्तुते। नारायण उपास्यः स्याद्गुरुनारायणः परः नारायणः परो बोधो नारायण नमोऽस्तुते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सेव्यो नारायणः शुद्धो नारायण नमोऽस्तुते। नारायण त्वमेवासि दहराख्ये हृदि स्थितः प्रेरकः प्रेर्यमाणानां त्वया प्रेरित मानसः। त्वद्याज्ञां शिरसा धृत्वा जपामि जन्पावनं नानोपासनमार्गाणां भवत्कृद्भावबोधकः नानोपासनमार्गाणां भवत्कृद्भावबोधकः। भावार्थकृद्भवातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं। त्वधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेतां च पुरस्कृत्य सर्वकामान् प्रदर्शयः। न मे त्वदन्यस्तत्रास्ति त्वदन्यन्न हि दैवतं न मे त्वदन्यस्तत्रास्ति त्वदन्यन्न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यवर्धनं। यावत् सांसारिको भावो मनसस्थो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वथा सर्वदा विभो। पापिनामहमेवाग्र्यो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तौ कोत्र दयनीयो मदन्योऽस्ति तौ कोत्र जगत्त्रये। त्वयाहं नैव सृष्टश्चैन्न स्यात् तौ दयालुता आमयो वा न सृष्टश्चेदौषधस्य वृथोदयः। पापसङ्घपरिश्रान्तं
पापात्मा पापरुद्धृत त्वदन्यः कोऽत्र पापेभ्यस्त्रातास्ति जगति तले। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव सेव्यश्च गुरुस्त्वमेव सर्वं मम देवदेव। प्रार्थनादशकं चैव मूलाष्टकमतः परं यः पठेत् शृणुयान्नित्यं तस्य लक्ष्मी स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चेत्तद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मी क्रुध्यति सर्वदा। एतत् संकलितं स्तोत्रं सर्वकामफलप्रदं लक्ष्मीहृदयकं चैव तथा नारायणात्मकं जपेद्यः संकलीकृत्य सर्वाभीष्टं वाप्नुयात्। नारायणहृदयमादौ जपत्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनर्नारायणं जपत्वा पुनर्लक्ष्मीनुतिं जपेत्। पुनर्नारायणं जाप्यं संकलीकरणं भवेत्। एवं मध्ये द्विवारेण जपेत् संकलितं तु तत् लक्ष्मीहृदयकं स्तोत्रं सर्वकामप्रकाशितं। तद्वज्जपादिकं कुर्याद् तत्संकलितं शुभं सर्वकामान् वाप्नोति आधिव्याधिभयं तदा। सर्वकामान् वाप्नोति आधिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यान् सर्वत्र प्रकाशयेत् इति गुह्यतं शास्त्रं प्राप्तं ब्रह्मादिकैः पुरा। तस्मात् सर्वप्रयत्नेन गोपयेत् साधयेत् सुधीः। यत्र पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं यत्रेतत्पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं भूतपैशाचवेताल भयं नैव तु सर्वदा। लक्ष्मीहृदयकं प्रोक्तं विधिना साधयेत् सुधीः। भृगुवारे च रात्रौ च पूजयेत् पुस्तकद्वयं सर्वथा सर्वदा सत्यं गोपयेत् साधयेत् सुधीः। गोपनात् साधनाल्लोके धन्यो भवति तत्त्वतः। उद्यादादित्यसङ्काशं पीतवासं चतुर्भुजं शङ्खचक्रगदापाणिं ध्याये लक्ष्मीपतिं हरिं। त्रैलोक्याधारचक्रं तदुपरि कमठं तत्र चानन्तभोगी तन्मध्ये भूमिपद्माङ्कुश शिखरदलं कर्णिकाभूतमेरुं। तत्रस्थं शान्तमूर्तिं मणिमयमुकुटं कुण्डलोद्भासिताङ्गं लक्ष्मीनारायणाख्यं सरसिजनयनं सन्ततं चिन्तयामि। नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तु ते। नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायण नमोऽस्तु ते। नारायणः परं धाम ध्यानं नारायणः परः नारायण परो धर्मो नारायण नमोऽस्तु ते। नारायणः परो वेद्यः विद्या नारायणः परः विश्वं नारायणः साक्षात् नारायण नमोऽस्तु ते। नारायणाद्विधिर्जातो जातो नारायणाद्भवः जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते। रविर्नारायणस्तेजः चन्द्रो नारायणो महः वह्निर्नारायणः साक्षात् नारायण नमोऽस्तु ते। नारायण उपास्यः स्याद्गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तु ते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं
सेव्यो नारायणः शुद्धो नारायण नमोऽस्तु ते। नारायण त्वमेवासि दहराख्ये हृदि स्थितः प्रेरकः प्रेर्यमाणानां त्वया प्रेरित मानसः। त्वद्याज्ञां शिरसा धृत्वा जपामि जन्पावनं नानोपासनमार्गाणां भवत्कृद्भावबोधकः। नानोपासनमार्गाणां भवत्कृद्भावबोधकः। भावार्थकृद्भवातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं। त्वधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेतां च पुरस्कृत्य सर्वकामान् प्रदर्शय। न मे त्वदन्यस्तत्रास्ति त्वदन्यन्न हि दैवतं। न मे त्वदन्यस्तत्रास्ति त्वदन्यन्न हि दैवतं। त्वदन्यं न हि जानामि पालकं पुण्यवर्धनं। यावत् सांसारिको भावो मनसस्थो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वथा सर्वदा विभो। पापिनामहमेवाग्र्यो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तव कोत्र। दयनीयो मदन्योऽस्ति तव कोत्र जगत्त्रये। त्वयाहं नैव सृष्टश्चैन्न स्यात् तव दयालुता। आमयो वा न सृष्टश्चेदौषधस्य वृथोदयः। पापसङ्घपरिश्रान्तं पापात्मा पापरुद्धृत त्वदन्यः कोत्र पापेभ्यस्त्रातास्ति जगति तले। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव सेव्यश्च गुरुस्त्वमेव सर्वं मम देवदेव। प्रार्थनादशकं चैव मूलाष्टकमतः परं यः पठेत् शृणुयान्नित्यं तस्य लक्ष्मीः स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चेत्तद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मी क्रुध्यति सर्वदा। एतत् संकलितं स्तोत्रं सर्वकामफलप्रदं लक्ष्मीहृदयकं चैव तथा नारायणात्मकं जपेद्यः संकलीकृत्य सर्वाभीष्टं वाप्नुयात्। नारायणहृदयमादौ जपत्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः। पुनर्नारायणं जपत्वा पुनर्लक्ष्मीनुतिं जपेत्। पुनर्नारायणं जाप्यं संकलीकरणं भवेत्। एवं मध्ये द्विवारेण जपेत् संकलितं तु तत् लक्ष्मीहृदयकं स्तोत्रं सर्वकामप्रकाशितं। तद्वज्जपादिकं कुर्याद् तत्संकलितं शुभं सर्वकामान् वाप्नोति आधिव्याधिभयं तदा। सर्वकामान् वाप्नोति आधिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यान् सर्वत्र प्रकाशयेत् इति गुह्यतं शास्त्रं प्राप्तं ब्रह्मादिकैः पुरा। तस्मात् सर्वप्रयत्नेन गोपयेत् साधयेत् सुधीः। यत्र पुस्तकं तिष्ठेल्लक्ष्मीनारायणात्मकं यत्र तत्पुस्तकं तिष्ठेल्लक्ष्मीनारायणात्मकं भूतपैशाचवेताल भयं नैव तु सर्वदा। लक्ष्मीहृदयकं प्रोक्तं विधिना साधयेत् सुधीः। भृगुवारे च रात्रौ च पूजयेत् पुस्तकद्वयं सर्वथा सर्वदा सत्यं गोपयेत् साधयेत् सुधीः। गोपनात् साधनाल्लोके धन्यो भवति तत्त्वतः। उद्यादादित्यसङ्काशं पीतवासं चतुर्भुजं शङ्खचक्रगदापाणिं ध्याये लक्ष्मीपतिं हरिं। त्रैलोक्याधारचक्रं तदुपरि
कमठं तत्र चानन्तभोगी तन्मध्ये भूमिपद्माङ्कुशशिखरदलं कर्णिकाभूतमेरुं तत्रस्थं शान्तमूर्तिं मणिमयमुकुटं कुण्डलोद्भासिताङ्गं लक्ष्मीनारायणाख्यं सरसिजनयनं सन्ततं चिन्तयामि। नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तुते। नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायण नमोऽस्तुते। नारायणः परं धाम ध्यानं नारायणः परः नारायण परो धर्मो नारायण नमोऽस्तुते। नारायणः परो वेद्यः विद्या नारायणः परः विश्वं नारायणः साक्षात् नारायण नमोऽस्तुते। नारायणाद्विधिर्जातो जातो नारायणाद्भवः जातो नारायणादिन्द्रो नारायण नमोऽस्तुते। रविर्नारायणस्तेजः चन्द्रो नारायणो महः वह्निर्नारायणः साक्षात् नारायण नमोऽस्तुते। नारायण उपास्यः स्याद्गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तुते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सेव्यो नारायणः शुद्धो नारायण नमोऽस्तुते। नारायण त्वमेवासि दहराख्ये हृदि स्थितः प्रेरकः प्रेर्यमाणानां त्वया प्रेरित मानसः त्वद्याज्ञां शिरसा धृत्वा जपामि जन्पावनं नानोपासनमार्गाणां भवत्कृद्भावबोधकः नानोपासनमार्गाणां भवत्कृद्भावबोधकः भावार्थकृद्भवातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेतां च पुरस्कृत्य सर्वकामान् प्रदर्शयः न मे त्वदन्यस्तत्रास्ति त्वदन्यन्न हि दैवतं न मे त्वदन्यस्तत्रास्ति त्वदन्यन्न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यवर्धनं यावत् सांसारिको भावो मनसस्थो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वथा सर्वदा विभो। पापिनामहमेवाग्र्यो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तौ कोत्र दयनीयो मदन्योऽस्ति तौ कोत्र जगत्त्रये त्वयाहं नैव सृष्टश्चैन्न स्यात् तौ दयालुता आमयो वा न सृष्टश्चेदौषधस्य वृथोदयः पापसङ्घपरिश्रान्तं पापात्मा पापरुद्धृत त्वदन्यः कोत्र पापेभ्यस्त्रातास्ति जगति तले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव सेव्यश्च गुरुस्त्वमेव सर्वं मम देवदेव। प्रार्थनादशकं चैव मूलाष्टकमतः परं यः पठेत् शृणुयान्नित्यं तस्य लक्ष्मी स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चेत्तद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मी क्रुध्यति सर्वदा। एतत् संकलितं स्तोत्रं सर्वकामफलप्रदं लक्ष्मीहृदयकं चैव तथा नारायणात्मकं जपेद्यः संकलीकृत्य सर्वाभीष्टं वाप्नुयात्। नारायणस्य हृदयमादौ जपत्वा ततः परं
लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जपत्वा पुनर्लक्ष्मीनुतिं जपेत् पुनर्नारायणं जाप्यं सङ्कलीकरणं भवेत् एवं मध्ये द्विवारेण जपेत् सङ्कलितं तु तत् लक्ष्मीहृदयकं स्तोत्रं सर्वकामप्रकाशितं तद्वज्जपादिकं कुर्याद् तत्सङ्कलितं शुभं सर्वकामान् वाप्नोति आधिव्याधिभयं तदा सर्वकामान् वाप्नोति आधिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यान् सर्वत्र प्रकाशयेत् इति गुह्यतं शास्त्रं प्राप्तं ब्रह्मादिकैः पुरा तस्मात् सर्वप्रयत्नेन गोपयेत् साधयेत् सुधीः यत्र पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं यत्र तत्पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं भूतपैशाचवेताल भयं नैव तु सर्वदा लक्ष्मीहृदयकं प्रोक्तं विधिना साधयेत् सुधीः भृगुवारे च रात्रौ च पूजयेत् पुस्तकद्वयं सर्वथा सर्वदा सत्यं गोपयेत् साधयेत् सुधीः गोपनात् साधनाल्लोके धन्यो भवति तत्त्वतः उद्यादादित्यसङ्काशं पीतवासं चतुर्भुजं शङ्खचक्रगदापाणिं ध्याये लक्ष्मीपतिं हरिं त्रैलोक्याधारचक्रं तदुपरि कमठं तत्र चानन्तभोगी तन्मध्ये भूमिपद्माङ्कुशशिखरदलं कर्णिकाभूतमेरुं तत्रस्थं शान्तमूर्तिं मणिमयमुकुटं कुण्डलोद्भासिताङ्गं लक्ष्मीनारायणाख्यं सरसिजनयनं सन्ततं चिन्तयामि नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तु ते नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायण नमोऽस्तु ते नारायणः परं धाम ध्यानं नारायणः परः नारायण परो धर्मो नारायण नमोऽस्तु ते नारायणः परो वेद्यः विद्या नारायणः परः विश्वं नारायणः साक्षात् नारायण नमोऽस्तु ते नारायणाद्विधिर्जातो जातो नारायणाद्भवः जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते रविर्नारायणस्तेजः चन्द्रो नारायणो महः वह्निर्नारायणः साक्षात् नारायण नमोऽस्तु ते नारायण उपास्यः स्याद्गुरुनारायणः परः नारायणः परो बोधो नारायण नमोऽस्तु ते नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सेव्यो नारायणः शुद्धो नारायण नमोऽस्तु ते नारायण त्वमेवासि दहराख्ये हृदि स्थितः प्रेरकः प्रेर्यमाणानां त्वया प्रेरित मानसः त्वद्याज्ञां शिरसा धृत्वा जपामि जन्पावनं नानोपासनमार्गाणां भवत्कृद्भावबोधकः नानोपासनमार्गाणां भवत्कृद्भावबोधकः भावार्थकृद्भवातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेतां च पुरस्कृत्य सर्वकामान् प्रदर्शय न मे त्वदन्यस्तत्रास्ति त्वदन्यन्न हि दैवतं न मे त्वदन्यस्तत्रास्ति त्वदन्यन्न हि दैवतं त्वदन्यं न हि जानामि
पालकं पुण्यवर्धनं। यावत् सांसारिको भावो मनसस्थो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वथा सर्वदा विभो। पापिनामहमेवाग्र्यो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तौ कोत्र दयनीयो मदन्योऽस्ति तौ कोत्र जगत्त्रये। त्वयाहं नैव सृष्टश्चेन्न स्यात् तौ दयालुता आमयो वा न सृष्टश्चेदौषधस्य वृथोदयः। पापसङ्घपरिश्रान्तं पापात्मा पापरुद्धृत त्वदन्यः कोत्र पापेभ्यस्त्रातास्ति जगति तले। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव सेव्यश्च गुरुस्त्वमेव सर्वं मम देवदेव। प्रार्थनादशकं चैव मूलाष्टकमतः परं यः पठेत् शृणुयान्नित्यं तस्य लक्ष्मी स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चेत्तद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मी क्रुध्यति सर्वदा। एतत् संकलितं स्तोत्रं सर्वकामफलप्रदं लक्ष्मीहृदयकं चैव तथा नारायणात्मकं जपेद्यः संकलीकृत्य सर्वाभीष्टं वाप्नुयात्। नारायणहृदयमादौ जपत्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जपत्वा पुनर्लक्ष्मीनुतिं जपेत्। पुनर्नारायणं जाप्यं संकलीकरणं भवेत्। एवं मध्ये द्विवारेण जपेत् संकलितं तु तत् लक्ष्मीहृदयकं स्तोत्रं सर्वकामप्रकाशितं। तद्वज्जपादिकं कुर्याद् तत्संकलितं शुभं सर्वकामान् वाप्नोति आधिव्याधिभयं तदा। सर्वकामान् वाप्नोति आधिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यान् सर्वत्र प्रकाशयेत् इति गुह्यतं शास्त्रं प्राप्तं ब्रह्मादिकैः पुरा। तस्मात् सर्वप्रयत्नेन गोपयेत् साधयेत् सुधीः। यत्र पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं यत्रेतत् पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं भूतपैशाचवेताल भयं नैव तु सर्वदा। लक्ष्मीहृदयकं प्रोक्तं विधिना साधयेत् सुधीः। भृगुवारे च रात्रौ च पूजयेत् पुस्तकद्वयं सर्वथा सर्वदा सत्यं गोपयेत् साधयेत् सुधीः। गोपनात् साधनाल्लोके धन्यो भवति तत्त्वतः इत्यर्थरहस्ये उत्तरभागे नारायणहृदयं सम्पूर्णम्।